वालकल्यवचनादर्शिन्यादाय विस्तृतः प्राचराजि सरस्वत्यां स्नात्वा श्रीश्रोवाच यैदं श्रेयाकाले योगारेभ्याग्रह तं नमस्यन्ति भूतानि मुञ्चते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा सदा कृतो त्रैलोक्यलक्ष्मी पूजे विनिदिव्यां सुराम्। ॐ तत्सत् श्रीनारायणार्पणमस्तु। ॐ विष्णवे नमः इति। आत्मानं परमं ध्यायेत् ध्येयं सत्सद्विहितं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरे। ॐ हरिर्विदध्यानं सर्वदक्षामि पद्मापदकेन्द्रविष्णे धरारिधर्माशरे सुधा पापासन्तदानोष्टगुणोष्टबाहो जये स्वां रक्षतुमस्य मूर्तिर्यालोकणेभ्यो वर्णस्य पाशात् हरे सुमाया भगवामनो व्याधिविक्रमागे वरुविस्वरूपा गौर्यशतव्याधिमुखादिशो प्रभोपायान् श्रीवस्त्रयुतवारि विमुक्तद्वयसमाट्टां दिशो विनेतो न्यूनं सगर्वा रक्षन्त सोमा धन्यकल्पा सतं नयोनि तदरोगणाः रामो त्रिकोटे सदविप्रवासे स लक्ष्मणो व्यभद्राकृतस्मात् मामुग्रधर्मादगिला प्रमादा नारायण पातु नरसाहस दत्तस्तयोगादयोगनाथ पायन्मुने सा कपिलाकरबन्धा सनत्कुमारो उद्गावदेवा दयश्री सामापतिदेव एकनाथ देवर्षिवर्या पुरुषार्जुनान्तरा कुर्मारिमानिर्याशेष धन्वन्तरि भगवान् पार्थपद्यात्मकाभयात्मना यज्ञस्य लोकानवताचरन्ता बलोगणात्मोदोदादयित्वा दैवायनो भगवान् प्रबोधात् पुत्रस्तुभाखण्डगणात् प्रमादात् कल्कीकरे कालमलात् प्रभातो धर्मावनाय कृतावतारा मां केशभोगतया प्रार्थनव्यान् गोविन्दासङ्गमात्रवेणो नारायण प्राणवदात् शक्ते मध्याह्ने विष्णुरन्द्रवाणी देवोपराणे मलोकधन्वासाय त्रिधामावतमाधवोम दोषे ऋषिकेशौदातरात्रे निशीतरेको वरिमन्मनाव श्रीवत्सधामा परात्रै सह प्रत्युषैः स्वशिधरो जनार्दन दामोदरो व्यासन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्ति चक्रव्युगान्तानलते महेके भ्रमसमन्ता भगवत्प्रयुक्तं दण्डविदण्डव्यरिसैन्यमासो गच्छन्यथावादसगो हुतास गदेशनिष्परसन्निष्फुलिङ्गे निष्पिण्य निष्पिण्डहिताभियासि कुष्माण्डवैनायकरक्षो भूताकां चूर्णयामि पम्याकुलानां प्रमदाप्रेतमात्रे पिशाचविद्राग्रहघोरदृष्टिं दयविलविद्रावैकृष्णभूरिणो भीमासनो हृदयानि कम्पय पङ्क्तिमधारा शिवराय सैन्यामि सप्रयुक्तो वचिन्ति चक्षुं धर्मा चन्द्रसादया दुषामगुणाहरपापरक्षसां यन्नो भयङ्करेभ्यो भूतेभ्यो एव च परिष्ठेभ्यो भूतेभ्यो एव सर्वाणि तानि भगवान् नामरूपात् प्रयन्तो संशयं सद्यो येन श्रेयः प्रदीपः अरुणो भगवान् स्तोत्रस्तोवसन्नमय प्रभु रक्षतशैषकृचेभ्यो विश्वसेना सुनाभिः सर्वापद्भ्यो हरेणामरूपया नायुधानिनां बुद्धिर्यमना प्राणाकान्तुभासभूषणा यथा हि भगवान् एव वस्तुतः सदसच्चय सत्येनानेन सर्वे अङ्गुरानुपद्रव यथैकाज्ञानभावानां विकल्पाय यथा स्वयं भूषणाय लिङ्गाख्या दत्ते शक्तिसमाय तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः सर्वेषु रूपेण सदा सर्वत्र सर्वगः विदेषु दिक्षु तमसा समन्तादन्तर्वै भगवान् नरसिंहः प्रापयलोकभयं स्वरेण स्वतेजसा ग्रस्तसमस्ततेजा भगवानिदमाख्यातं वर्मनारायणात्मकं विदेशच्छन्दसायेन दंसितौ सुरयूतवान् एतद्धारयमाणस्तो यं यं पश्यति रक्षसा पदा वा संशय सद्यः साधसात् विमुञ्चते न भूतस्ति स्वयं तस्य विद्यं धारयतो भवेत् राजसदृढादिभ्यो व्यग्रादिभ्यः सकलैः इमां विद्यां पुराकर्षे कौशिको धारयन्तु जा योगधारणया सङ्गं जौ समर्पणमयि तस्योपरि विमानेन गन्धर्वापदे कदा ययो चित्रतस्त्रिभिर्वृतो यत्र निरक्षया गगनान्यपदसद्यः सैमामयवास्थिरः सबालकिल्यवदनादश्विन्यादाय विस्मितः राष्ट्रपराधि सरस्वत्यं स्नापधामसमनभगात् श्रीशुकोवाच यैदं श्रेयःकाले योधारयिताद्रः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा सदा कृतो त्रैलोक्यलक्ष्मीं भुजे विनिधिजनमेश्वराम्। ॐ तस्य श्रीनारायणार्पणमस्तु। ॐ विष्णवे नमः।